हरे यमा सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगो सर्वदशप्रतपात्यतिष्ठदशाङ्गुलं पुरुषये वेदगुं सर्वं यद्भूतं यजभव्यं भूतं मृतद्वशेषानो यदन्येन तिरोहति। मैं सहायक प्रोफेसर डॉक्टर धर्मेंद्र तिवारी, वेद विभाग, जुथालाल संस्कृत महाविद्यालय मझवलिया, पश्चिमी चंपारण। मैं आज उपशास्त्री में पढ़ाई जाने वाली याज्ञवल्क्य शिक्षा के कुछ व्याख्यात्मक भाग पर प्रकाश डालेंगे जो विद्यार्थियों के लिए उपयोगी होगा। खदिरादि वृक्षाणाम दंत धावने ग्राह्यता निरूपणम। खदिरस्य कदम्बस्य करवीरकरंजकौ सर्वे कंटकिनः पुण्या क्षीरीणस्य यशस्विनः तेनस्य करणे सौक्ष्म्यं माधुर्यं चैव जायते। अन्वयः खदिरः च कदम्बः च करवीरः करकंचकौ सर्वे कंटकिनः पुण्यः च क्षीरिणः यशस्विनः भवन्ति। तेनात्र प्रकृतावसरे कीमायातन्मिति निर्दिष्ट फलम यथा तेन अस्य करणे सौक्ष्म्यं च माधुर्यम् एव जायते। व्याख्या अस्य श्लोकस्य व्याख्या खदिरा च कदम्ब च आम्रादि वृक्षाणां दन्तधावनातिरिक्तं केषां वृक्षाणां दन्तधावनार्थं ग्राह्यमित्याह खदिरः खैर इति भाषायां सुप्रसिद्धः। कथ निर्माण वृक्षः च पुनः कदम्ब वृक्षः श्रीकृष्ण सेवितः च भूयः करवीरा करकंचकौ करवीरंच करंकश्च तौ चार्थे द्वंद्व करंच एव करंचक स्वार्थेन कन् एतन्नामकौ वृक्षौ सर्वे जे वृक्षा निषेधास्तदितरः खदिरादि व्यतिरिक्तः कंटकिनः कंटकयुक्तः दुग्धस्राविनो वृक्षः दन्तानां शुद्धिकरणे निर्विवाद रूपेण ग्राह्यः ते कंटकिनः कंटकः सन्ति जेषु ते कंटकिनो वृक्षः पुण्यदायकः च पुनः क्षीरिणः क्षीरं दुधमस्ति जेषु वृक्षेषु ते यशस्विनः यशोदायकः भवन्ति इति शेषः। अस्मिन् विषये निषेधयोर्भूयसी चर्चा विद्यते। अतः दन्तधावनार्थं जे ग्राह्या सन्ति तेस्वे तेन दन्तधावनेन अस्य वेदाभ्यास निरतस्य शिष्यस्य कर्णे कंठोच्चारणात्मके वाच इंद्रियोत्पादके वर्णोच्चार विधौ सूक्ष्म भावापन्नम सारल्यम च पुनरपि माधुर्यं मधुर्भावापन्नम प्रसादयुक्तं ध्यायते समुत्पन्नो भवति इत्यर्थः। मेधाशक्त्युत्पादनाय शिष्यं भक्षणीयं त्रिफलं लवणाक्तां वै भक्षे शिष्यकः सदा क्षीण मेधा जनन्येषा स्वरवर्णकरी तथा। अन्वयः लवणक्तां त्रिफलां वै शिष्यकः सदा भक्षेत ऐसा क्षीण मेधा जननी तथा स्वरवर्णकरी भवति विशेषः।
व्याख्या तल्लवणेन सिंधुदेशोद्भवेन सैंधवेन लवणेन न तो सामुद्र जल निर्मितेन लवणेन आक्ताम युक्ताम सहितामित्यर्थः। त्रिफलाम हरितकी विभीतका आमलकादीनां त्रयाणाम अमृतानां समाहारः ताम त्रिफला शब्दस्य स्त्रीलिंगे शक्तिरत स्त्री से स्त्रीणामिति भाव्यम यत्तु केनाप्याचार्येण त्रयाणामिति लिखितं तन्न रोचते यतो हि त्रिफला कफपिताग्नि मे कुष्ठहरासरा चक्षुष्या दीपनीरुच्या विषमज्वरनाशिनी इत्यादौ सर्वत्र आयुर्वेदे स्त्रीलिंगे शक्ति किन्नत्र समाहारे पुंस्त्वं भवेत् वै निश्चयेन सुनिश्चिते नैतत् कर्तव्यमिति भावः। शिष्यः शासितुं योग्यः शिष्यः शासितुं योग्यः शिष्यः सासु अनुष्ठिते वेदाध्ययनशील छात्रः सदा सर्वदा नित्यं सायं भोजनान्ते प्रातः दन्तधावनान्ते च भक्षणं कुर्यात् स्नीयादिति जतः तस्मात् कारणात् एषा समुचितमात्रया गृहीता सती समपरिमाणा तिस्त्रीणां त्रिफलादीनां स्वतृतीयांश मितसैन्धवलवणमिश्रिता शीतलोदकेन स भक्षिता यदि स्यात् तदा क्षीणमेधा जननी क्षीणा विलुप्ता चासो मेधा बुद्धि तस्याः जननी उत्पादिका प्रसवित्री इत्येव न हि स्वरवर्णकरी स्वरस्य प्राण संजीवनस्य चाक्षरस्य तस्योत्पादकेन्द्रियबलस्य च करिकर्त्री जायत इति। हस्तसंचालनेन बिना वेदाध्ययनं निषिद्धं सर्वत्रैव हस्तचालनेन बिना वेदाध्ययनं निषिद्धं। हस्तहीनं तु जोधीते मंत्रं वेद विदो विदुः न साधयेद्याजुषानि भुक्तं व्यंजनं यथा अन्वयाजा मंत्रं हस्तहीनं अधीते तो जाजुषानि यथा अव्यंजनं भुक्तं न साधयेत् इति वेदविदः विदुः। जह वेदाध्येता व्याख्या जह वेदाध्येता पुरुषः शिष्यः मंत्रं वैदिकं मंत्रं हस्तहीनं हस्तेन हस्तसंचालनेन विना हस्तस्वर प्रदर्शनेन विनेत्यर्थः अधीते अध्ययनं करोति तस्य पुरुषस्य पठितो वेदः तो पुनः जाजुषानि वेदानुष्ठानानि अत्र जजुः पदं वेदोपलक्ष्यकं यथा जेन प्रकारेण अव्यंजनकं न विद्यते व्यंजनम दधि जीरकादि मिश्रित संस्करणं जत्र तद अव्यंजनम भुक्त भोजनम कृतमन्नादिकम रसादि परिपाक रूपम फलम च अफलम न प्राप्नोति तथैव हस्त संचालनेन बिना वेद पाठोपि सिद्धिं न प्रददाति। हस्तहीन वेद पाठेन अवैदिकत्वं सिद्ध्यति। ऋचो यजुषि सामानि हस्तहीनानि यः पठेत् अनृचो ब्राह्मणस्तावद् जावस्वारं न विन्दति। अन्वय या ऋचा है जजूसी सामानि हस्तहीनानि पठेत तावद अंद्रिचा ब्राह्मणः जावत स्वारं न विन्दति। जह मन विप्रः वेद पाठका द्विजा रीच इति बहुवचनान्तं पदम ऋग्वेदोपलक्ष्यकं जजुखी जजुर्वेदमन्त्राणि सामानि सामगायनानि सामवेदानि हस्तहीनानि मन हस्तसंचालनहीनानि बिना हस्त प्रदर्शनेन हीनानि पठेत् अध्ययनं कुर्यात् सः एवं भूता पुरुषः तावत् कालपर्यन्तम् अंद्रिचा ऋग्रहितः अत एव अवैदिकः अयमिति ब्राह्मण द्विजन्मा विप्रः इति विशेषण भुष्यते मानवैरिति
यमवस्थाया अवस्था तावदेवावजावद जावत काल पर्यंतम स्वारम स्वर संबंधी हस्त संचालनम सरस्थानम न नहि विन्दन्ति अधिग्रहणम करोति अत्र आशयः वेदाध्ययने स्वर व्यक्त्यर्थम हस्त संचालनस्य महत्वं सर्वाधिकं वर्तते। अतो यदि ऋग्वेदस्य ऋचः यजुर्वेदोक्ताः मंत्रा सामवेदस्य गायनानि हस्तहीनानि यच्छात्रः पठेत् सो वैदिक इति जनैः घोष्यते तथा च महत्पवादं प्राप्नोति सैषा स्थितिस्तावदेव तिष्ठति यावद् हस्तसञ्चालनपूर्वकं वेदाध्ययनं करोति अतो वेदपाठे हस्तसञ्चालनम् आवश्यकम् इति। हस्तहीन पठनस्यादृष्टं फलं किं भवति? हस्तहीनं तु जोदीते स्वरवर्णविवर्जितं ऋग्यजुःसामभिर्दग्धो बीयोनिमधिगच्छति। अन्वयः तोजा स्वर वर्ण विवर्जितम हस्तहीनम च अधीते स ऋग्यजुः सामभि दग्धा बीयोनिम अधिगच्छति। व्याख्या तु पुनश्च यः मनुष्यः स्वरवर्ण विवर्जितं स्वरवर्णस्य विवर्जितस्तम उदात्तादि स्वर अक्षररहितं हस्तहीनं हस्तसञ्चालन विरहितं च पुनः अधीते अध्ययनं करोति स एवं भूतः पुरुषः ऋग्यजुःसामभिः ऋग्वेद यजुर्वेद सामवेदादिभिः दग्धा दाहं प्राप्तः योनिं निम्नलोकं निरय अधिगच्छति लभते। अतः केनापि पुरुषेण हस्तसञ्चालनहीनं पाठः न कर्तव्यः वा वैदिकः हस्तसञ्चालनहीन पाठः न कर्तव्यः इति निषेधः। वेदाध्ययने दृष्टादृष्टफलकमर्थ ज्ञानमपेक्षितं ज्ञातव्यश्च तथैवार्थो वेदानां कर्मसिद्धये पठन्मात्रा पपाठातु पंके गौरिव सिद्धति। अन्वया तथैव कर्मसिद्धये वेदानाम् अर्थः ज्ञातव्यः यतः मात्रा पाठतु पंके गौ इव पठन् सिद्धति। येन प्रकारेण दृष्टादिष्टफलोत्पत्त्यर्थं हस्तेन प्रदर्शनाय स्वरवर्णयोर्ज्ञानमावश्यकं तथैव तेनैव प्रकारेण कर्मसिद्धये कर्मणः कार्यस्य सिद्धि प्रयोजनं निष्पत्तिस्तस्यै दृष्टादृष्टफलयुक्तं कर्म प्रसादयितुं वेदानां ऋग्वेद यजुर्वेद सामवेदानाम् अर्थः वर्णार्थः प्रयोजनञ्च ज्ञातव्यः जानीयात्। यथा दृष्टादृष्टफलोत्पत्तये हस्तप्रदर्शनम् आवश्यकं भवति तद्वद् कर्मणः सिद्धये वेदार्थज्ञानम् आवश्यकं यस्मात् कारणात् अर्थज्ञानं विना मात्राभिज्ञानं न भवति। मात्रायाश्च पठता एकस्या अपि मात्राया अशुद्धपाठात् तु पुनः पंके कर्दमेन कीचड़युक्ते गौधेनुः सीदति क्लेशं प्राप्नोति तथैव प्रकारेण पठन् अध्ययनं कुर्वन् वेदपाठ का क्लेशं प्राप्नोति इत्यर्थः। आगमं कुरु यत्नेन कारणं हि तदात्मकम् आस्येन च स्वयं कुर्यात् पठन नान्यं मतिर्भवेत् न चास्य मुष्टिबन्धी स्यान् चातुत्तममाचरेत् हि कारणं तदात्मकम् आगमं यत्नेन कुरु पठन् अध्येता आस्येन स्वयं कुर्यात् अन्यमतिः न भवेत् च अस्य मुष्टिबन्धी न स्यात् च अत्युत्तमं न आचरेत्। वेदपाठ समये पाठो न भवेदेत्यर्थः शिष्यायोपदित्याचार्यः हि यस्मात् कारणात् कारणं फलप्राप्तेः कारणभूतं यत् मात्रादिज्ञानं तदात्मकं तस्य अर्थज्ञानस्य आत्मभूतम् अतः अस्मात् कारणात् आगमम् अर्थसाधकं वेदाङ्गघटकं वेदाङ्गानि च शिक्षा कल्पत व्याकरणं निरुक्तं ज्योतिष ज्योत्सन तथा छन्दशास्त्रमिति
जतनेन प्रयत्नेन आवश्यक्यम इति मत्वा सावधानतया कुरु तज्ज्ञाने सतर्को भवेति अद्वैतारम शिष्यम प्रत्युपदेशत आचार्यस्य इत्युच्चार्यक्षरोच्चारणे हस्तस्य मुखस्य च द्वयो समान रूपेण अस्थायित्व निर्दिष्टम अतः परम तत्र जे आकृति दोषा भवन्ति तान्नपि हेयत्वेन परित्यागायोपदित्याचार्य किं पुनः पठन् अध्ययनं कुर्वन् वेदादित्वा आसेन मुखे स्थितेनाक्षरेण सह स्वयं कर्म कुर्यात विधीत अन्यम मति भिन्न बुद्धि न भवेत महि भूया सावधानतया हस्त सन्निवेश कुर्यादिति च पुनः प्रकारेण